నోబితా, ఈ రోజు మన గురువు గారు మంగిపూడి భవానీ శంకర్ శర్మ గారు చండీ పారాయణం చేస్తున్నారు. వెళ్దాం పదా. అవునా డోరేమోన్? చండీ పారాయణం వలన లాభాలేంటి? చండీ పారాయణం వలన ముఖ్యంగా శత్రునాశనం, ఆరోగ్యం, మనశ్శాంతి లభిస్తాయి. అవునా డోరేమోన్? పద, మనం కూడా లోపలికి వెళ్ళి విందాం. ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्वरमणिः श्रीपादम् अथ गलास्तोत्रम् अस्य श्रीवद्गलास्तोत्रमहामन्त्रस्य विष्णुऋषिः अनुष्टुप्छन्दः महालक्ष्मीर्देवता जगदम्बाप्रियतये सप्तस्ति पाठाङ्गत्वेन जपे पारायणे विनियोगः। ॐ नमश्चिण्डकायै मार्कण्डेय उवाच ओं जगन्ती मंगलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शबाधात्री स्वाहा स्मृता नमोस्तुते यत् देहि चामुण्डेश्वरी भूतातिहारिणी सर्वदेवी सर्वज्ञ देवी कामराज नमोस्तुते मदकीटविग्रही विधातवरदे नमः। रूपं देहि जगन्तेहि शोधिः विशोधिः विशास्त्रनिर्नाशभक्ता नास्पदे नमः। रूपं देहि जगन्तेहि शोधिः विशोधिः भक्तबीजपदे देवी चण्डमुण्डविनाशिनी रूपं देहि जगन्तेहि शोधिः विशोधिः शुम्भसैन्यशुम्भस्यात्मं रक्षसैन्यतिनी रूपं देहि जगन्तेहि शोधिः विशोधिः मध्यताण्डी देवी सर्वसौभाग्यदायिनी रूपं देहि जगन्तेहि शोधिः विशोधिः अचिन्त्यरूपचक्रे सर्वशत्रुनाशिनी रूपं देहि जगन्तेहि शोधिः विशोधिः यतेभ्यः सर्वदा भक्त्याजन्यके रूपं देहि जगन्तेहि शोधिः विशोधिः समद्व्यवर्ते बहुत्वां जन्यके व्याधिनाशिनी रूपं देहि जगन्तेहि शोधिः विशोधिः देहि सौभाग्यमारोग्यं देहि मे परमस्थं रूपं देहि जगन्तेहि शोधिः विशोधिः देहि दुष्टानाशं देहि परमुच्चकैः रूपं देहि जगन्तेहि शोधिः विशोधिः देहि देहि ज्ञानं देहि परमांशयं रूपं देहि जगन्तेहि शोधिः विशोधिः सदासदाशिवरत्मनिकृष्टे चरणेम्बिके रूपं देहि जगन्तेहि शोधिः विशोधिः विद्यावन्तं लक्ष्मीवन्तं लक्ष्मीवन्तं च मान्तु रूपं देहि जगन्तेहि शोधिः विशोधिः सर्वभुजचतुर्वर्गसंस्थिते परमेश्वरी रूपं देहि जगन्तेहि शोधिः विशोधिः मातृस्थानात् संस्थिते परमेश्वरी रूपं देहि जगन्तेहि शोधिः विशोधिः देवी प्रचण्डपुत्रं रूपं देहि जगन्तेहि शोधिः विशोधिः अत्रि मनोरमां देहि मनोभक्तानुसारिणीं आरण्यं संसारसागरशिखरोत्पवां स्तोत्रं पठित्वा महास्तोत्रं पठेन नरः चतुर्दशति सम्भावनापथं प्रदां ओं नमश्चिण्डकायै देव्याः अग्रस्तोत्रं सर्वं श्रीपरदेवतार्पणमस्तु। డోరేమోన్, పారాయణం బాగా చేశారు కదా? అవును నోబితా హబో, చాలా బాగా జరిగింది. మీరు కూడా మీ గోత్రనామాలతో చండీ పారాయణం చేయించుకోదలుచుకుంటే మంగిపూడి భవానీ శంకర్ శర్మ గారికి కాల్ చేయండి 6301465417. మరిన్ని వీడియోస్ కోసం లైక్, షేర్, ఫాలో చేయడం మర్చిపోకండి. మళ్ళీ కలుద్దాము. బాయ్.